नमस्ते देवदेवेश नमस्ते राक्षसान्तका नमस्ते वा न राधिशा नमस्ते वायुनन्दना नमस्त्रिमूर्तिवपुषे वेदवेद्याय ते नमः रेवानदीविहाराय सहस्रभुजधारिणे सहस्रवनितालोलाकपिरूपाय कपिरूपायते नमा शताननवधार्धाय पञ्चाननधराय च सुवर्चला कलत्राय तस्मै हनुमते नमा कर्कटीवधवेलायां षाडननाधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमा रामाङ्कमुद्राधाराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रत्मने नमः सर्वस्वतन्त्रदेवाय नानायुधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय रावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्निवासिने आर्तानां रक्षणाय वेद नमा सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावर्णधरायास्तु पापनाशायते नमा गङ्गातीरे विप्रमुख्य कपिलानुग्रहेच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्यायज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः यज्ञकर् ते यज्ञभोक्त्रे नानाविद्याविहारिणि त्रिमूर्तितेजो वपुषे दिव्यरूपाय ते नमा मा हेयरम्भाविहारिणि भक्तोद्यानवसन्ताय सर्वभूतात्मने नमः वल्लरीर्ययुक्ताय सहस्रास्वरधाय च गुण्डाक्रियागीतगान चतुराय नमो नमः पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेषाय बहुरूपायते नमः लङ्किणीवधवेणाय मष्टादशभुजात्मनि ध्वजदत्तप्रसन्नाय अग्निगर्भायते नमः पृष्टोरोहविहाराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्तकाञ्चनवर्णाय वीररूपाय ते नमः तप्तकाञ्चनवर्णाय वीररूपाय ते शक्तिं पाशं चकुन्तं परशुमपि हलन्तो मरं खेटकं वा शङ्खचक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मम् द्विजवभुजवरैकड्गमपाद्य मपाद्यदानम् वन्देहं वायुसूनुं सुररिपुमथनम् भक्तरक्षाधुरीणम् नमस्ते देवदेवेशा नमस्ते राक्षसान्तका नमस्ते वा नमस्ते वायुनन्दना नमस्त्रिमूर्तिवपुषे वेदवेद्याय ते रेवानदी विहाराय सहस्रभुजधारिणे सहस्रवनितालोलकपिरूपायते नमः शताननवधार्थाय पञ्चाननधराय च सुवर्चला कलत्राय तस्मै हनुमते नमः कर्कटीवधवेलायाम् शाडननाधराय च सर्वलोकहितार्धाय वायुपुत्राय तेन रामाङ्कमुद्राधाराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रत्मने नमः सर्वस्वतन्त्रदेवाय नानायुधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मयि रावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रिपूर्णाय भक्तानां हृन्निवासिनी आर्तानां रक्षणाधाय वेद विजायते नमः सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे हेतवे नानावन्नधरायास्तु पापनाशायते न मा गङ्गातीरे विप्रमुख्य कपिलानुग्रहेच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्यायज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपायते ते नमः यज्ञकर्त्रे यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपायते नमा न मा कदलीफलहस्ताय हेयरम्भाविहारिणी भक्तोद्यानवसन्ताय सर्वभूतात्मने नमा वल्लरीर्ययुक्ताय सहस्रास्वरथाय च गुण्डाक्रियागीतगान चतुराय नमो नमः पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवी नरवानरवेशाय बहुरूपाय ते नमा लङ्किणी वधवेणाय मष्टादशभुजात्मने ध्वजदत्तप्रसन्नाय अग्निगर्भाय ते नमः पृष्ठहविहाराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमा पम्पातीरविहाराय केसरीनन्दनाय च तप्त काञ्चनवर्णाय वीररूपाय ते नमः तप्त काञ्चन वीररूपाय ते नमः शक्तिं पाशं चकुन्तं परशुमपि हलन्तो मरं खेटकं वा शङ्खचक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विजवभुजवरैकड्गमपाद्यदानम् वन्देहं वायुसूनुं सुररिपुमधनं भक्तरक्षाधुरीणम् नमस्ते देवदेवेश नमस्ते राक्षसान्तका नमस्ते वानराधीशा नमस्ते वायुनन्दना नमस्त्रिमूर्तिवपुषे वेदवेद्यायते नमः रेवानदीविहाराय सहस्रभुजधारिणे कपिरूपायते नमा शताननवधार्धाय पञ्चनधराय च सुवर्चला कलत्राय तस्मै हनुमते नमः कर्कटीवधवेलायां षाडनधराय च सर्वलोकहितार्धाय वायुपुत्राय ते नमः रामाङ्कमुद्राधाराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रत्मने नमः सर्वस्वतन्त्रदेवाय नानायुधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च वज्रदेहायते वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्निवासिने आर्तानां रक्षणाय वेदविजायते नमः सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे हेतवे नानावन्नधरायास्तु पापनाशायते नमा गङ्गातीरे विप्रमुख्य कपिलानुग्रहेच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्यायज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपायते नमा यज्ञकर्ते यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपायते नमा कदलीफलहस्ताय हेयरम्भाविहारिणि भक्तोद्यानवसन्ताय सर्वभूतात्मने न मा वल्लरीर्ययुक्ताय सहस्रास्वरधाय च गुंडा गुण्डाक्रिया गाना चतुराया नमो नमः पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेशाय बहुरूपाय ते नमः लंकिनी वधवेलाया मष्टादशभुजात्मने ध्वजदत्तप्रसन्नाय अग्निगर्भाय ते नमः वृष्टोरोहविहाराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्तकाञ्चनवर्णाय वीररूपाय ते नमः तप्त काञ्चनवर्णाय वीररूपाय ते नमः शक्तिं पाशं चकुन्तं परशुमपि हलन्तोमरं खेटकं वा शङ्खचक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विजवभुजवरैकड्गमपाद्यदानं वन्देहं वायुसूनु सुररिपुमथनं भक्तरक्षाधुरीणम्